चतुष्षष्टितमः सर्गः। रामक्रोधः। स दीनो दीनया वाचा लक्ष्मणं वाक्यमब्रवीत्। शीघ्रं लक्ष्मण जानीहि गत्वा गोदावरीं नदीम् अपि गोदावरीं सीता पद्मान्यानयितुं गता। एवमुक्तस्तु रामेण लक्ष्मणः पुनरेव हि नदीं गोदावरीं रम्यां जगाम लघुविक्रमः। तां लक्ष्मणस्तीर्थवतीं विचित्वा राममब्रवीत्। नैनां पश्यामि तीर्थेषु कृशतो न शृणोमि मे। कन्नु सा देशमापन्ना वैदेही क्लेशनाशिनी। न हितं वेद्मि वै राम यत्र सा तनुमध्यमा। लक्ष्मणस्य वच श्रुत्वा दीनः सन्तापमोहितः रामः समभिचक्राम स्वयं गोदावरी नदीं। सतामुपस्थितो रामः क्व सीतेत्येवमब्रवीत्। भूतानि राक्षसेन्द्रेण वधार्हेण हृतामपि न तां शशंसु रामाय तथा गोदावरी नदी। ततः प्रचोदिता भूतैः शंसामयि तां प्रियामिति। न च साभ्यवदत्सीतां पृष्टा रामेण शोचता। रावणस्य च तद्रूपं कर्माणि च दुरात्मनः। ध्यात्वा भयात्तु वैदेहीं सा नदी स शशंसताम्। निराशस्तु तया नद्या सीतया दर्शने कृतः। उवाच रामः सौमित्रिं सीतादर्शनकर्षितः। एषा गोदावरी सौम्या किञ्चिन्न प्रतिभाषते। किन्नु लक्ष्मण वक्ष्यामि समेत्य जनकं वचः। मातरञ्चैव वैदेह्या विना तामहमप्रियं। या मे राज्यविहीनस्य वने वन्येन जीवितः। सर्वं व्यपानयच्छोकं वैदेही क्वनु सा गता। ज्ञातिपक्षाविहीनस्य राजपुत्रीमपश्यतः। मन्ये दीर्घा भविष्यन्ति रात्रयो मम जाग्रतः। मन्दाकिनीं जनस्थानमिमं प्रस्रवणं गिरिं। सर्वाण्यनुचरिष्यामि यदि सीता हि दृश्यते। एते मृगा महावीर्या मामीक्षन्ते मुहुर्मुहुः। वक्तुकामा इव हि मे इङ्गितान्युपलक्षये। तांस्तु दृष्ट्वा नरव्याघ्रो राघवः प्रत्युवाचः। क्व सीतेति निरीक्षन् वै बाष्पसमृद्धया गिरा। एवमुक्ता नरेन्द्रेण ते मृगाः सहसोत्थिताः। दक्षिणाभिमुखाः सर्वे दर्शयन्तो नभस्थलं। मैथिलीह्रियमाणा सा दिशं यामन्वपद्यत। तेन मार्गेण धावन्तो निरीक्षन्ते नराधिपं। येन मार्गञ्च भूमिञ्च निरीक्षन्ते स्म ते मृगाः। पुनश्च मार्गमिच्छन्तो लक्ष्मणेनोपलक्षिताः। तेषां वचन सर्वस्वं लक्षयामास चेङ्गितम्। उवाच लक्ष्मणो ज्येष्ठं धीमान् भ्रातरमार्तवत्। क्व सीतेति त्वया पृष्टा यथे मे सहसोत्थिताः। दर्शयन्ति क्षितिञ्चैव दक्षिणाञ्च दिशं मृगाः। साधु गच्छावहि देव दिशमेतां हि नैऋतीं। यदि स्यादागमः कश्चित् आर्या वा साथ लक्ष्यते। बाढमित्येव काकुत्स्थः प्रस्थितो दक्षिणां दिशं। लक्ष्मणानुगतः श्रीमान् वीक्षमाणो वसुन्धराम्। एवं सम्भाषमाणौ तावन्योन्यं भ्रातरावुभौ। वसुन्धरायां पतितं पुष्पमार्गमपश्यतां। तां पुष्पवृष्टिं पतितां दृष्ट्वा रामो महीतले। उवाच लक्ष्मणं मीरो दुःखितो दुःखितं वचः। अभिजानामि पुष्पाणि तानीमानीह लक्ष्मण। अपि नद्धानि वैदेह्या मया दत्तानि कानने। मन्ये सूर्यश्च वायुश्च मेदिनी च यशस्विनी। अभिरक्षन्ति पुष्पाणि प्रकुर्वन्तो मम प्रियम्। एवमुक्त्वा महाबाहुं लक्ष्मणं पुरुषर्षभः। उवाच रामो धर्मात्मा गिरिं प्रस्त्रवणाकुलं। कच्चित् क्षितिभृतान्नाथ दृष्टा सर्वाङ्गसुन्दरी। रामा रम्ये वनोद्देशे मया विरहिता त्वया। क्रुद्धोऽब्रवीद् गिरिं तत्र सिंहः क्षुद्रमृगं यथा। तां हेमवर्णां हेमाभां सीतां दर्शय पर्वता। यावत् सानूनि सर्वाणि न ते विध्वंसयाम्यहम्। एवमुक्तस्तु रामेण पर्वतो मैथिलीं प्रति। दर्शयन्निव तां सीतां नादर्शेत राघवे। ततो दाशरथी राम उवाच च शिलोच्छयम्। मम बाणाग्निर्दग्धो भस्मीभूतो भविष्यसि। असेव्यः सर्वतश्चैव निस्तृणद्रुमपल्लवः। इमां वा सरितं चाद्य शोषयिष्यामि लक्ष्मण। यदि नाख्याति मे सीतामद्य चन्द्रनिभानना। एवं स ऋषितो रामो दिधक्षन्निव चक्षुषा। ददर्श भूमौ निष्क्रान्तं राक्षसस्य पदं महत्। त्रस्ताया रामकाङ्क्षिण्याः प्रधावन्त्या इतस्ततः। रक्षोसेनानुवृत्ताया मैथिल्याश्च पदान्यथा। स समीक्ष्य परिक्रान्तं सीतया राक्षसस्य च। भग्नं धनुश्च तूणी च विकीर्णं बहुधा रथं। सम्भ्रान्तहृदयो रामः शशंस भ्रातरं प्रियं। पश्य लक्ष्मणवैदेह्याः शीर्णा कनकबिन्दवः।
भूषणानां हि सौमित्रे माल्यानि विविधानि च तप्तबिन्दुनिकाशैश्च चित्रैक्षत च बिन्दुभिः आवृतं पश्य सौमित्रे सर्वतो धरणीतलं मन्ये लक्ष्मणवैदेही राक्षसैः कामरूपिभिः भित्त्वा विभत्ता वा भक्षिता वा भविष्यति तस्या निमित्तं वैदेह्याद्वयोर्विवदमानयोः बाभोवयुद्धं सौमित्रे घोरं राक्षसयोर्यः मुक्तामणिचितं चेदं तापनीयविभूषितं धरण्यां पतितं सौम्य कस्य भग्नं महद्धनुः राक्षसानामिदं वत्स शूराणामथवापि वा तरुणादित्यसङ्काशं वैदूर्यगुलिकाचितं विशीर्णं पतितं भूमौ कवचं कस्य काञ्चनं छत्रं शतशलाकं च दिव्यमाल्योपशोभितं भग्नदण्डमिदं कस्य भूमौ सम्यङ् निपातितं काञ्चनोरच्छदाश्च मे पिशाचवदनाः कराः भीमरूपा महाकायाः कस्य वा निहतारणे दीप्तपावकसङ्काशो द्युतिमान् समरध्वजः अपविद्धश्च भग्नश्च कस्य सङ्ग्रामिको रथः रथाक्षमात्रा विशिखास्तपनीयविभूषणाः कस्ये मे विहता बाणाः प्रकीर्णा घोरकर्मणाः शरावरौ शरैः पूर्णौ विध्वस्तौ पश्य लक्ष्मण प्रतोदाभीषु हस्तोऽयं कस्यायं सारथिर्हतः कस्येमो पुरुषव्याघ्रशयाते निहतौ युधि चामरग्राहिणौ सौम्य सोष्णीशमणिकुण्डलौ पदवी पुरुषस्यैषा व्यक्तं कस्यापि रक्षसः वैरं शतगुणं पश्य ममेदं जीवितान्तकं सुघोरहृदयैः सौम्या राक्षसैः कामरूपिभिः हृता मृता वा सीता सा भक्षिता वा तपस्विनी न धर्मस्त्रायते सीतां ह्रियमाणां महावने भक्षितायां हि वैदेह्यां हृतायामपि लक्ष्मण के हि लोके प्रियङ्कर्तुं शक्ताः सौम्यममेश्वराः कर्तारमपि लोकानां शूरं करुणवेदिनम् अज्ञानादवमन्येरन् सर्वभूतानि लक्ष्मण मृदुं लोकहिते युक्तं दान्तं करुणवेदिनं निर्वीर्य इति मन्यन्ते नूनं मां त्रिदशेश्वराः मां प्राप्य हि गुणोदोषः संवृतः पश्य लक्ष्मण अद्यैव सर्वभूतानां राक्षसामभवाय च संहृत्यैव शशिज्योत्स्नां महान् सूर्य इवोदितः संहृत्यैव गुणान् सर्वान् मम तेजः प्रकाशये नैव यक्षा न गन्धर्वा न पिशाचा न राक्षसाः किन्नरा वा मनुष्या वा सुखं प्राप्स्यन्ति लक्ष्मण ममास्त्रबाणसम्पूर्णमाकाशं पश्य लक्ष्मण निस्सम्पातं करिष्यामि ह्यद्यत्रैलोक्यचारिणां सन्निरुद्धग्रहगणमावारीतनिशाकरं विप्रनष्टानलमरुद्भास्करद्युतिसंवृतं विनिर्मथितशैलाग्रं शुष्यमाणजलाशयं ध्वस्तद्रुमलतागुल्मं विप्रनाशितसागरं त्रैलोक्यन्तो करिष्यामि संयुक्तं कालधर्मणा न तां कुशलिनीं सीतां प्रदास्यन्ति यदीश्वराः अस्मिन् मुहूर्ते सौमित्रे मम द्रक्ष्यन्ति विक्रमं नाकाशमुत्पतिष्यन्ति सर्वभूतानि लक्ष्मण मम चापगुणोन्मुक्तैर्बाणजालैर्निरन्तरम् अर्दितं मम नाराचैर्ध्वस्तभ्रान्तमृगद्विजं समाकुलममर्यादं जगत्पश्याद्य लक्ष्मण आकर्णपूर्णैर्षुभैर्जीवलोकं दुरासदैः करिष्ये मैथिलीहेतोरपिशाचमराक्षसं मम रोषप्रयुक्तानां सायकानां बलं सुराः द्रक्ष्यन्त्यद्य विमुक्तानाममर्षाद् दूरगामिनां नैव देवा न दैतेया न पिशाचा न राक्षसाः भविष्यन्ति मम क्रोधात् त्रैलोक्ये विप्रनश्चिते देवदानवयक्षाणां लोका ये राक्षसामपि बहुधा निष्पतिष्यन्ति बाणोघैः शकलीकृताः निर्मर्यादानान्निमाल्लोकान् करिष्यामि यद्य सायकैः हृतां मृतां वा सौमित्रे न दास्यन्ति ममेश्वराः तथा रूपां हि वैदेहीं न दास्यन्ति यदि प्रियां नाशयामि जगत्सर्वं त्रैलोक्यं सचराचरं यावद्दर्शनमस्या वै तापयामि च सायकैः इत्युक्त्वा रोषतां राक्षः स्फुरमाणोष्ठसम्पुटः वल्कलाजिनमाबध्य जटाभरणबन्धयत् तस्य क्रुद्धस्य रामस्य तथा भूतस्य धीमतः त्रिपुरं जघ्नुषः पूर्वं रुद्रस्येव बभौ तनुः लक्ष्मणादथ चादाय रामो निष्पीड्यकार्मुकं शरमादाय सन्दीप्तं घोरमाशीविषोपमं सन्दधे धनुषि श्रीमान् रामः परपुरञ्जयः युगान्ताग्निरिव क्रुद्धो इदं वचनमब्रवीत्
यथा जरा यथा मृत्युः यथा कालो यथा विधिः नित्यं न प्रतिहन्यन्ते सर्वभूतेषु लक्ष्मण तथाहं क्रोधसंयुक्तो न निर्वार्योऽस्म्य संशयं पुरेव मे चारुदतीमनिन्दितां दिशन्ति सीतां यदि नाद्य मैथिली सदेव गन्धर्वमनुष्यपन्नगं जगत्सशैलं परिवर्तयाम्यहम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अरण्यकाण्डे रामक्रोधो नाम चतुष्षष्टितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।